नारायणाय स्वाहा ओम माधवाय स्वाहा गोविंदाय नमः नालो पर्याय చేయగలుగుకోండి ओम प्राणाराधन्य ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा गोविंदाय नमः विष्णुर्वसुधरः प्रविघ्नवामनः श्रीधरः ऋषिकेशः पद्मनाभः दामोदराय नमः श्रीकृष्ण वासुदेव प्रद्युम्न अनिरुद्ध पुरुषोत्तमोच्चर्याण सिंहाच्चरजनार्दन उपेन्द्र हरे श्रीकृष्णाय नमः ओम श्रीकृष्ण परब्रह्मणे नमः यस्यो नाम रूपाभ्यां या देवी सर्वमङ्गलानि तयो सम्पूर्णात्मभ्यां सर्वतो जयमङ्गलं लाभस्तेषां जयस्तेषां कृतस्तेषां परानुः हर हर महादेव ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय रूपाभ्यां या देवी सर्वमङ्गलानि तयो सम्पूर्णात्मभ्यां सर्वतो जयमङ्गलं लाभस्तेषां जयस्तेषां कृतस्तेषां परानुः येषां देवरस्या मोहृदयस्वाजनार्दनः आपदामहर्तारं दातारं सर्वसंधरां लोकाभिरामं शरीरामं भूया भूया नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरणे त्र्यम्बके गौरी नारायणे नमोऽस्तुते श्रीलक्ष्मीनारायणाभ्यो नमः उमामहेश्वराभ्यो नमः वाणीहिरण्यगर्भाभ्यो नमः शशिपुरन्दराभ्यो नमः अरुन्धती वासिष्ठाभ्यो नमः सीतारामाभ्यो नमः सर्वेभ्यो महाजनेभ्यो नमः अयं मुहूर्तः शुभ मुहूर्तो अस्तु अंदर కూడా ఒక పర్యాయం ముక్కుపెట్టుకోండి ప్రాణాయామం చేయండి ఓం భూః ఓం భువః ఓం శివః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం ఓం నక్షత్రవరేణ్యం మధ్యో దేవస్య ధీమహి ధియో